वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डॉक्टर एस.टी.के. रंगाचार्युलु, आंध्रदेशीयः, राजमहेन्द्रनगरे संस्कृतकलाशालायाः प्राचार्यपदवीं निरूह्य इदानीं निवृत्तः। अद्य तावत् वैयाकरणमतोन्मज्जना नामिका कारिका ग्रन्थः भट्टोजीदीक्षितैः विरचितः। तस्य व्याख्यानं कौण्डभट्टेन लिखितं। तस्यैव भूषणसारः इति व्यवहारः। अस्य भूषणसारग्रन्थस्य बहूनि व्याख्यानानि सन्ति। तस्मिन् ग्रन्थे ये मुख्यांशाः वर्तन्ते इदानीं तान् मुख्यांशान् पाठयामि। आदौ कुर्पच्यान्तेषु धात्वर्थभावनाप्रतीतिः अस्ति वा न वा, तादृशप्रतीतौ यः विशेषः तस्य विवरणम्। एवं ओदनस्य पाकः इत्यस्य साधुत्वम् अस्ति वा न वा इति विचारः। स्तोकं पचति इतिवत् स्तोकं पाकः स्तोकपाकः इत्येवं प्रयोगः साधुर्वा न वा। क्रोधभूतो भावः द्रव्यत् प्रकाशते इति महाभाष्यकाराणां वाक्यं यद्वर्तते तस्य विवरणं, तादृश भाष्यविरोध परिहारश्च अद्य पाठयामि। आदौ तिङन्तेष्विव कृदन्तेष्वपि भावनायाः प्रतीतिरस्ति इति वैयाकरणानां सिद्धान्तः। अयं च सिद्धान्तः मुनित्रयसम्मत एव। यतो हि आख्यातशब्दे नाम आख्याते शब्दौ यस्मिन् तत् आख्यातशब्दं। तस्मिन् तिङन्तद्वैघटिकवाक्ये साध्यत्वेन सिद्धत्वेन च भावना प्रतीति प्रसिद्धा इति भट्टोजीदीक्षितेन आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता इति लिखितं। तत्र आख्यातशब्दे नाम तिङन्तद्वैघटिकवाक्ये इत्यर्थः। तत्र साध्यत्वेन सिद्धत्वेन च उभयदा भावना प्रतीतिः प्रसिद्धा। एकेन तिङन्तेन भावनायाः साध्यत्वेन, अन्येन तिङन्तेन सिद्धत्वेन च भानम्। यथा पशुमृगो धावति, अत्र क्रियाद्वयं वर्तते अस्मिन् प्रयोगे। एका दृश्यक्रिया, अन्या धावनक्रिया। उभावपि तिङन्तौ। धावति इति तिङन्तेन साध्यावस्थापन्ना क्रिया अभिधीयते। तर्हि पश्या इत्यनेन सिद्धावस्थापन्ना भावना अभिधीयते। यतो हि क्रियापि कृत्रिमं कर्म इत्युक्तं भाष्यकारेणेव। तद्रीत्या क्रिययापि क्रिया ईप्सिता भवति इति
दर्शनमपि सिद्धत्वेन भासते। अतः प्रकृत्यर्थमुख्यविशेष्यकत्वेन एकमृगाभिन्न आश्रियका या वर्तमाना धावनक्रिया तत्कर्मकं यदिष्टसाधनीभूतं दर्शनं तदनुकूला तत्कर्तृका क्रिया इति पश्चिमृगो धावति इति वाक्यस्य शाब्दबोधः सिद्ध्यति। एवं रीत्या तिङन्तद्वैरतिवाक्येषु यथा सिद्धावस्थापन्ना भावना साध्यावस्थापन्ना भावना प्रतीयते, एवं कृत्प्रत्ययान्तेष्वपि प्रकृतिप्रत्ययभागाभ्यां साध्यावस्थापन्ना भावना सिद्धावस्थापन्ना भावना च अभिधीयते। मीमांसकमतरीत्या यत्र लिङ्गलोट्तव्यत्प्रत्ययान्ताः वर्तन्ते, नाम यस्मिन् वाक्ये लिङ्गलोट्तव्यत्प्रत्ययान्तपदप्रयोगः वर्तते, तत्रैव भावनायाः प्रतीतिः। चैत्रस्तण्डुलं पचति रामः वरं गच्छति इत्यादौ तावत् भावनायाः प्रतीतिरेव नास्ति तेषां मते। तर्हि कृत्प्रत्ययान्तस्तरे अत्र तिङन्तप्रयोगस्यैव अभावात् तत्र भावनायाः प्रतीतिः नास्ति इति किं वक्तव्यं? तत्तु अयुक्तमिति वैयाकरणानां सिद्धान्तः सप्रमाणतया निरूपितः। इदानीं न केवलं तिङन्तेषु यथा पश्चिमृगो धावति इति तिङन्तद्वैरतिवाक्ये क्रियाद्वयेन एकया क्रियया साध्यावस्थापन्ना भावना, अन्यया क्रियया सिद्धावस्थापन्ना भावना यथा अभिधीयते, तथा कृत्प्रत्ययान्तेष्वपि भागाभ्यां नाम प्रकृतिप्रत्ययात्मकभागाभ्यां, यतो हि कारिकाया आख्यातभागे शब्दाभ्याम् इत्युक्तं, आख्यातशब्दे भागाभ्याम् इति द्विवचनान्तप्रयोगः तत्र वर्तते। अत्र भागशब्देन प्रकृतिप्रत्ययोर्ग्रहणम्। अतः कृत्प्रत्ययान्ते प्रकृतिप्रत्ययभागाभ्यां साध्यावस्थापन्ना भावना तथा सिद्धावस्थापन्ना भावना अभिधीयते। नाम प्रकृतिभागेन साध्यावस्थापन्ना भावना अभिधीयते, प्रत्ययभागेन सिद्धावस्थापन्ना भावना अभिधीयते इति तात्पर्यम्। अत्र च किं वा प्रमाणम्? अस्ति खल्वपि विशेषः तिङभिहितस्य भावस्य कृदभिहितस्य च कृदभिहितो भावः द्रव्यवद्भवति इति सार्वधाकेयकूसूत्रव्याख्यानावसरे भाष्यकारेण उक्तम्। अस्ति खल्वपि विशेषः तिङभिहितस्य भावस्य, तिङ साध्यावस्थापन्ना भावना अभिधीयते, कृदभिहितस्य च कृदभिहितस्य भावस्य नाम कृदभिहितो भावः सिद्धावस्थापन्ना, तदेव उक्तं भवता कृदभिहितो भावः द्रव्यवद्भवति। द्रव्यं तावत् सिद्धमेव, अतः कृदभिहितस्य भावस्य सिद्धावस्थापन्नतया भासते। एवं अन्यः स्वभावो बाह्यः इति प्रकृत्यर्थादिति च परिभाष्यं प्रमाणम्। एकेन भागेन साध्यावस्थापन्ना भावना, अन्येन भागेन सिद्धावस्थापन्ना भावना इत्येवं रीत्या उभयविधभावना प्रतीतो प्रमाणौ अस्ति खल्वपि इत्यादि सार्वधातुकसूत्रस्य भाष्यं। तत्रैव अन्यः खलु स्वभावो बाह्यः इत्यादिना यदुक्तं भाष्यकारेण तच्च प्रमाणभूतं भवति। तत्र उक्तं कैयटेन न हि क्रिया क्रियया समवायं गच्छति, द्वयोः क्रिययोः सम्बन्धः कथम्? अतः धात्वर्थक्रियायाः साध्यत्वेन रूपेण भावनं, प्रत्ययबोध्यक्रियायाः सिद्धत्वेन रूपेण भावनं।
तस्य अयं भावः उभयत्र साध्यावस्थापन्ना भावना यदि अभिधीयते तर्हि द्वयोः समवायः कथं वा तदेव उक्तं खलु न हि क्रिया क्रियया समवायं गच्छति इति। अथवा उभाभ्यां भागाभ्यां सिद्धत्वेन भानौ इति यद्युच्यते तदापि समन्वयः न घटते, समवायः द्वयोः क्रिययोः न घटते। तस्मात् प्रकृतिभागेन साध्यावस्थापन्ना भावना प्रत्ययभागेन सिद्धावस्थापन्ना भावना प्रतीयते इत्युक्तं। मार्चण्ड एवञ्च धातुना साध्यत्वरूपधर्माक्रान्ता प्रत्ययेन नाम घयादिप्रत्ययैः सिद्धत्वरूपधर्माक्रान्ता च क्रिया भासते इति शाब्दिकव्यवस्था मुनित्रयवचनमनुसृत्य न हि एतावता क्रियाद्वयं भासते। एकस्मिन् वाक्ये द्वयोः क्रिययोः भासमाने कथं वा समन्वयः इति शङ्का अपि जायते खलु। न तथा शङ्कितव्यं। क्रियाद्वयं नास्ति, क्रियाद्वयस्य भानं नास्ति, एक एव अर्थः वाचकभेदेन धर्मद्वयाक्रान्तो भासते। यथा पाकः पचधातोः घञ् प्रत्यये पाकः इति भवति। अस्मिन् घञन्ते प्रकृतिभागे नाम पचु इति प्रकृतिभागे साध्यत्वविशिष्ट तत्तत् क्रियात्वरूपविशेषः प्रत्ययभागे नाम घञ् प्रत्ययभागेन सिद्धत्वाख्य सामान्यञ्च वर्तते। नाम प्रकृतिभागे विशेषात्मकत्वेन प्रत्ययभागे सामान्यात्मकत्वेन च भावनायाः प्रतीतिः। भावना एकेव, तत्र किञ्चित् भेदः वर्तते। एकत्र विशेषरूपेण भानौ, अन्यत्र नाम प्रत्ययभागे सामान्यरूपेण भानौ। तदेव सामान्यं धातूनाम् अनेकार्थत्वात् घयन्तभूधातुवाच्यं भावे इति भावशब्देन बोधितम्। एवञ्च पाकः इत्यादौ पचाद्यर्थ पोत्कारादिविशेषाः धातुना विशेषणतया साध्यत्वेन तदर्थं तद्विशेषकसामान्यं प्रत्ययेन विशेष्यतया सिद्धत्वेन च भासते। एवं एकेव क्रिया उभयधा भासते इति अवगम्यते। तथा च सिद्धावस्थापन्नः धात्वर्थः भावः तत्र वाच्ये धातोः घञ् स्यात् इति भावे इति सूत्रस्य अर्थः सिद्ध्यति। उदाहरणानि पाकः पाकौ इत्यादि। अत एव घञर्थस्य वाचकत्वमेव न तु द्योतकत्वम्। कुतः विशेष्यत्वेन भानात् सामान्यविशेषात्मकतया भानात् तत्रापि विशेष्यत्वेन भानात् न तस्य द्योतकत्वं किन्तु वाचकत्वमेव। एवञ्च प्रकृतिभागेन साध्यत्वेन भानं प्रत्ययभागेन सिद्धत्वेन भानं। किं नाम साध्यत्वम् इति चेत् क्रियान्तर आकाङ्क्षा अनुत्तापकतावच्छेदक रूपवत्वम्। क्रियान्तर आकाङ्क्षा नाम चैत्रः तण्डुलं पचति इति वाक्ये चैत्रः किं करोति इति प्रश्ने पचति इत्युत्तरं प्रसिद्धम्। पचति इति समाधानानन्तरं पुनः किं करोति इति प्रश्नस्य अवकाशः एव नास्ति। चैत्रः तण्डुलं स्थाल्यां काष्ठैः इति वाक्यं यदि समाधानतया उक्तं चेत्
चैत्रः स्थाल्यां काष्ठैः किं करोति इति पुनः प्रश्नः उत्पद्यते। परन्तु किं करोति चैत्रः इति प्रश्नस्य चैत्रः तण्डुलं पचति इत्युक्ते तस्मिन् समाधानवाक्यश्रवणानन्तरं पुनः प्रश्नस्य अवकाशः एव नास्ति। अतः क्रियान्तर आकाङ्क्षा अत्र नास्ति। पचति समाधानानन्तरं किं करोति इति आकाङ्क्षायाः उत्थितिरेव नास्ति। अतः क्रियान्तर आकाङ्क्षा अनुत्तापकतावच्छेदकरूपवत्वमेव साध्यत्वम् इत्युक्तम्। यत्र तावत् क्रियान्तर आकाङ्क्षायाः उत्थितिः पाकः भवति वा अभूद्वा भविष्यति वा इत्येवं प्रश्नपरम्परायाः अवकाशः वर्तते। नाम सिद्धपदार्थस्य विषये क्रियान्तर आकाङ्क्षा वर्तते, साध्यपदार्थविषये क्रियान्तर आकाङ्क्षायाः उत्थितिर्नास्ति। एवञ्च यत्र क्रियान्तर आकाङ्क्षायाः अवकाशो नास्ति तत् सिद्धत्वम्। प्रकृते घयाद्युपस्थाप्य या क्रिया लिङ्गसङ्ख्यान्वयिनी जनार्दनः अथवा पाको भवति, तत्र पाकः इति घयन्तस्थले या क्रिया सिद्धत्वेन रूपेण भासते इत्युक्तं खलु। तत्र घयाद्युपस्थाप्य या क्रिया तत्र लिङ्गसङ्ख्ययोः अन्वयः। एवं कारकाणामपि अन्वयः। घयन्तेषु क्रिया सर्वदा सिद्धत्वेनैव भासते। एवं तर्हि ओदनं पचति इति वाक्यं लोके प्रसिद्धतया श्रूयते। तत्र पचति इति तिङन्तश्रवणात् क्रियाप्रतीतिरस्ति। धात्वर्थ व्यापाराश्रयत्वेन चैत्रादीनां कर्तृत्वं, तज्जन्यफलाश्रयत्वेन ओदनस्य कर्मत्वम्। एवञ्च चैत्रः ओदनं पचति इति साधुप्रयोगः। कृदन्तस्थलेपि तिङन्तस्थले एव भावना प्रतीतिरस्ति इत्यङ्गीकारे ओदनं पचति इतिवत् ओदनस्य पाकः इति प्रयोगः साधुर्वा न वा इति सन्देहः। अत्र मीमांसकैरुक्तं सर्वाण्यपि कारकाणि आख्यातोपात्तभावनायामेव अन्वियन्ति। आख्योपात्तभावना इत्यस्य तेषां मते धात्वर्थव्यापारे अन्वयः इति नाङ्गीकुर्वन्ति खलु। भावना आख्यातेन अभिधीयते न धात्वर्थेन। अतः आख्यातार्थभावनायामेव यथा चैत्रस्तण्डुलं पचति, यथा चैत्रः स्थाल्यां काष्ठैः तण्डुलं पचति इति वाक्येपि सर्वेषां कारकाणां चैत्र काष्ठ एवं स्थाली एतेषां कारकाणां सर्वेषां भावनायामेव अन्वयः। सा च भावना न धातुना अभिधीयते किन्तु आख्यातेनैव तेषां मते। अतः सर्वाण्यपि कारकाणि आख्यातोपात्तभावनायामेव अन्वियन्ति। ओदनं पचति इत्यत्रापि आख्यातार्थभावनायाम् ओदनम् इति कर्मकारकौ अन्वेति। तर्हि तथा ओदनस्य पाकः इति वक्तुं शक्यते वा? तस्य वाक्यस्य तस्य प्रयोगस्य साधुत्वम् अस्ति वा? किञ्च काष्ठकरणकः पाकः, पाके काष्ठस्य करणत्वं, काष्ठैः पचति। चैत्रः काष्ठैः ओदनं पचति।
तत्र काष्ठानां करणत्वम् एवञ्च काष्ठकरणकः पाकः इत्यर्थे काष्ठे पचति इति प्रयोगः प्रसिद्धः लोके तस्य साधुत्वं निश्चिप्रचम् न तु काष्ठैः पाकः इति वक्तुं शक्यते। अतः ओदनकाष्ठादीनां नाम ओदनस्य पाकः इत्यत्र ओदनस्य काष्ठैः पाकः इत्यत्र अत्र काष्ठस्य कारकत्वं नैव घटते। कुतः इति चेत् कृदन्ते भावनायाः प्रतीत्यभावात् भावनाप्रतीत्यभावे कारकत्वमेव न सिद्ध्यति। एवञ्च एवं स्थिते धातुभागेन असत्त्वभावनाभिधाने न किमपि प्रमाणं वर्तते। कृदन्तेपि आख्यात अभावात् पचति इत्यत्र यथा तिप्रत्ययः श्रूयते नथा प्रत्ययः अत्र नास्ति, दिवादिप्रत्ययः नास्ति, तत्र आख्याताभावात् कृदन्तेपि सिद्धत्वेन भावना प्रतीतो प्रमाणमपि नास्ति इति मीमांसकानाम् आशयः। परन्तु मीमांसकानां ऋष्यनुभवविरोधः प्रसज्यते। न केवलं युक्ति प्रमाणं परन्तु उक्तिप्रामाण्यमपि आवश्यकम्। दर्शनेषु उभयोरपि प्रामाण्यम् आवश्यकम्। तेषां मते युक्तिप्रामाण्यमेव वर्तते, उक्तिप्रामाण्यं नास्ति। यतोहि मीमांसकोक्तरीत्या ऋषिवचनविरोधः प्रसज्यते। कथमिति चेत् ओदनं पचति इतिवत् ओदनस्य पाकः इत्यादि कृदन्तेपि ओदनादेः कारकत्वं तत्पूर्वकं कर्मत्वादिकं च मुनित्रीय उपदिष्टमेव। मीमांसकोक्तरीत्या आख्यातस्य भावनावाचित्वैव असिद्धतया नाम कृदन्तेषु कारकाणाम् आख्यातभावनायाम् अन्वयः इति कथं वा वक्तुं शक्यते। अतः भावनापि धात्वर्थी एव, आख्यातार्थभावना इति वक्तुं नैव शक्यते। भावनाप्रतीतिः अस्ति एव, न तत्र विप्रतिपत्तिर्नास्ति यस्य कस्यापि, परन्तु सा च भावना आख्यातेन अभिधीयते वा उत धातुना अभिधीयते वा। आख्यातार्थः इत्युक्तौ ऋषिवचनविरोधः प्रसज्यते। अतः प्रकृत्यर्थः इति वक्तव्यं, नाम धात्वर्थः इत्येव वक्तव्यं। सर्वेषां कारकाणां भावनान्वयः इति तेषां वचनमनुसृत्यैव सर्वेषां कारकाणां नाम रामः काष्ठैः स्थाल्याम् ओदनौ इत्येतेषां सर्वेषां कारकाणां तस्मिन् धातुर्धभावनायामेव अन्वयः। अतः ओदनस्य पाकः नाम ओदनकर्मकः पाकः इत्यर्थे ओदनस्य पाकः इति प्रयोगः साधुरेव खलु। कथं वा ओदनकर्मकः इत्यर्थः लभ्यते इति चेत् कृष्णकर्तृकः जगत्कर्मकः सृष्ट्यनुकूलो व्यापारः इत्यर्थे जगदकर्ता कृष्णः इति प्रयोगः प्रसिद्धः। जगदकर्ता कृष्णः इत्यत्र कृष्णस्य कर्तृत्वं
तत्र विप्रतिपत्तिः अथवा सन्देहः नास्ति। परन्तु स्याद्बोधे तावत् कृष्णकर्तृकः अनन्तरं जगत्कर्मकः जगतः इत्युक्तौ। तत्र जगतः इत्यत्र षष्ठी कर्तृकर्मणोः कृति इति सूत्रेण विहिता। सा च षष्ठी कथं वा कदा भवति? कृद्योगे भवति। कस्मिन् अर्थे भवति? कर्मण्येव भवति। सूत्रकारेण उक्तं कर्तरि कर्मणि कृति कृद्योगे षष्ठी कर्तृकर्मणोः कृति। చాలా विस्पष्टतया सूत्रकारेण लिखितं। तत्र प्रकृतिभागेन धातुना साध्यावस्थापन्ना भावना, कृत्प्रत्ययेन सिद्धावस्थापन्ना भावना च अभिधीयते। कृञिधात्वर्थव्यापारजन्यफलाश्रयत्वेन नाम कृञिधातुप्रयोगे प्रकृतिभागेन व्यापारः अभिधीयते। यथा चेतुस्तुण्डलं पचति इत्यादौ पचु इति धातुना व्यापारः अभिधीयते, फलञ्च अभिधीयते। तथा कृञिधातुप्रयोगे प्रकृतिभागेन धात्वर्थव्यापारः अभिधीयते। तज्जन्यफलाश्रयत्वेन जगतः कर्ता कृष्णः इत्यत्र जगतः कर्मत्वं। तत्र कर्ता इति कृदन्तप्रयोगः। एवञ्च कृदन्तप्रयोगस्य योगात् नाम सम्बन्धात् जगच्छब्दात् कर्मार्थे कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी विधीयते सूत्रकारेण। यदि मीमांसकोक्तरीत्या भावनायाः प्रतीतिरेव नास्ति कृदन्तेषु इत्युच्यते, तर्हि व्यापारजन्यफलाश्रयत्वेन जगतः कर्मत्वं कथम् आयाति? यदि व्यापारः अभिधीयते तज्जन्यं यत्फलं तदाश्रयत्वेन इति वक्तुं शक्यते। तादृशकर्मत्वस्यैव अभावे जगतः जगतः कर्ता कृष्णः इत्यत्र कर्तृकर्मणो कृति इति सूत्रेण षष्ठी इत्येवं सूत्रकारस्य विधानमेव असङ्गतं स्यात्। तद्विधानसामर्थ्यात् तद्विधानमेव कृदन्तेष्वपि भावनायाः प्रतीतिरस्ति इत्यवश्यं वक्तव्यम् अङ्गीकार्यञ्च। अत्र आख्यातस्य आश्रयणात् भावनायाः आख्यातस्य अश्रवणात् आख्यातस्य अश्रवणात् पाकः तिवादिप्रत्ययस्य श्रवणं नास्ति खलु। अतः भावनायाः अप्रतीतौ तज्जन्यफलाश्रयत्वेन कर्मत्वाभावात् कर्मषष्ठीविधानम् असङ्गतम्। एवमेव ओदनस्य पाकः इत्यत्रापि तेनैव सूत्रेण कर्मणि षष्ठी। ओदनस्य पाकः इत्यत्र कृदन्तयोगात् तादृश कृदन्तभावनाजन्यफलाश्रयत्वेन ओदनस्य कर्मत्वात् कर्मषष्ठी सिद्ध्यति। एवञ्च कर्मषष्ठ्यन्तस्य कृतर्थभावनायां नाम सिद्धावस्थापन्नभावनायाम् अन्वयः इति ओदनं पचति इति वतु ओदनस्य पाकः एवं काष्ठैः पाकः इत्यादीनि प्रयोगानि सर्वाणि प्रामाणिकान्येव। यद्यपि मीमांसकैः ओदनस्य पाकः इत्यादीनां साधुत्वसम्पादनाय ओदनस्य पाकः भवति इति तिङन्तम् अध्याह्रियते। ओदनस्य पाकः इति प्रयोगः तेषामपि इष्ट एव, परन्तु
తేషాం మతరీత్యా తిగంతపద అశ్రవణాత్ భావనా కథం ప్రతీయతే ఇది శంకా కృతా. తస్య సమాధానం తైరేవ ఉక్తం. అస్తు అత్ర తిగంతస్య శ్రవణం నాస్తి, అతః భవతి ఇతి క్రియా అధ్యాహ్రియతే, ఓదనస్య పాకः భవతి ఇతి. తదా తిగంతభావనాయామేవ ఓదనాదేः అన్వయः. యద్వా నిర్వర్త్యతే ఇత్యాది సకర్మకధాతు ప్రకృతిగా తిగంతం అత్యాహార్యం. ఓదనస్య పాకः నిర్వర్త్యతే ఉత్పాద్యతే ఇది అర్థः. నిర్వృత్తి నామ ఉత్పాదనం. ఓదనాదేः ప్రథమతః భావనాయాం కర్మత్వేన అన్వయేపి పార్ష్ణికం ధాత్వర్థేపి కర్మత్వం. అతః వినా తిగంతం ద్వితీయాధికారక విభక్తి అసాధురేవ. అతః తిగంతం అధ్యాహృత్య తద్వాచ్య భావనాయాం కారకాణాం అన్వయే ఓదనస్య పాకः కాష్టైః పాకः ఇత్యాది ప్రయోగాः సాధవः इति वक्तुं शक्यते इति मीमांसकैः समाधानमुक्तं. परन्तु कृदन्तयोगे षष्ठीविधानफल कर्तृकर्मणोः कृति इति ऋषिवचनविरोधः अक्षत एव खलु. अतः अध्याहृतदिगन्तभावनायाम् अन्वयः इत्येषा रीतिः अप्रामाणिकी. कृदन्तयोगे एव षष्ठी विधीयते कर्तृकर्मणोः कृति इति. तत्र तिगन्तपदप्रयोगस्य अध्याहार एव नास्ति, अध्याहारस्य आवश्यकत्वमेव नास्ति. किञ्च आख्यातार्थभावनायां कारकान्वय उपपत्तिये तिगन्ताध्याहारे तु नलो काव्यनिष्ठाकरार्थतॄणाम् इति सूत्रेण लादेशयोगे षष्ठीनिषेधपरः ऋषिवचनविरोधस्य प्रसज्यते. ओदनस्य पाकः इत्यत्र तिगन्तपदश्रवणाभावात् ओदनस्य पाकः भवति इति तिगन्तपदक्रियाध्याहारे तत्र न लोकाव्ययनिष्ठाकरद्धतॄणां लादेशेन योगः तत्र वर्तते. तत्र लादेशि योगे षष्ठी न प्राप्नोति, षष्ठी न भवति इति निष्कर्षतया न इत्युक्तं सूत्रे न लोकाव्ययनिष्ठाकरद्धतॄणामिति. अतः ओदनस्य पाकः भवति इति प्रयोगस्येव सर्वात्मना असाधुत्वम्. अतः फलव्यापारौ धात्वर्थाविति सूत्रवार्तिकभाष्यकाराणां सिद्धान्तः. तद्रीत्या तिङ्श्रवणे यदा भावनायाः प्रतीतिः तदा कृदन्तेपि नाम ओदनस्य पाकः काष्ठैः पाकः इत्यादावपि प्रचीभागेन भावनायाः प्रतीतिरिति सर्वेषां कारकाणां तादृशभावनायामेव अन्वयः इति सूत्रवार्तिकभाष्यकाराणाम् आशयः. प्रकृतिभागेन धातुना साध्यावस्थापन्ना पदरूपा व्यापाररूपा च क्रिया अभिधीयते. प्रत्ययभागेन तु सिद्धावस्थापन्ना क्रिया. कृदन्तस्तरे पाकः इत्यादौ प्रकृतिभागेन అంటే नाम धातुभागेन साध्यावस्थापन्ना भावना, प्रत्ययभागेन नाम घयादिप्रत्ययैः सिद्धावस्थापन्ना भावना क्रिया. तदेव आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता साध्यास्थाधनरूपता साध्यावस्थापन्ना क्रिया साधनावस्थापन्ना क्रिया इति दीक्षितेरुक्तम्. एवञ्च धातूपात्तभावनानिरूपितकारकत्वस्य तज्जन्यविकृत्यादिरूपफलाश्रयत्वेन कर्मत्वस्य च ओदनादेः निराबाधतया निरुक्तव्यवस्था प्रमाणपदवीम् अधिरोहित एव.
तस्मात् तिङन्तस्थले इव पाक इत्यादिघयाद्यन्तस्थलेऽपि कारकत्वं तद्व्याप्य कर्मकरणत्वादिकञ्च ऋषिवचन अविरुद्ध एव। स्तोकं पचति, स्तोकपाकः, स्तोकं पाकः, येषु प्रयोगेषु कस्य वा साधुत्वं कस्य वा असाधुत्वम् इति विचारयामः। स्तोकाभिन्नपाकः इत्यर्थे स्तोकं पचति इति सर्वसम्मतः प्रयोगः। तत्र विप्रतिपत्तिर्नास्ति, शङ्कापि नास्ति। परन्तु स्तोकाभिन्न विकिलित्यनुकूलो व्यापारः इत्यर्थे स्तोकं पाकः इति प्रयोगः। एवं शोभनं पाकः, मृदुपाकः इत्यादि प्रयोगाश्च दृश्यते। तत्र स्तोकशोभन मृद्वादेः अध्याहृततिङन्त प्रतिपादित क्रियायां कुदर्थे नाम घञर्थक्रियायां वा नान्वेति, किन्तु विकिलितरूपे पच्यर्थफलांशे अन्वेति। अतएव स्तोकम् इति द्वितीया सिद्ध्यति। फलस्यापि व्यपदेशवद्भावेन फलाश्रयत्वात् तेन कर्मत्वात् तत्समानाधिकरणस्तोकादेरपि फलाश्रयत्वेन द्वितीया सिद्ध्यत्येव। यद्वा धात्वर्थभावनां प्रति फलांशस्य कर्मतया तद्वाचकस्य अप्रातिपदिकत्वात् ततो द्वितीयायाः अप्रवृत्तावपि तत्समानाधिकरणस्तोकादिपदात् कटोपि कर्मा भीष्मादयोपि कटं भीष्मं कुरु इति समर्थसूत्रस्थ महाभाष्यवचनमनुसृत्य द्वितीयायाः प्रवृत्तिः। एवमेव शोभनं पाकः, मृदुपाकः इत्यादि प्रयोगाः साधुप्रयोगाः दृश्यन्ते। अत्रापि फलस्यापि क्रियाजनकत्वात् उतज्ञानपूर्वकं क्रियोत्पादनं वर्तते। एवञ्च ज्ञानगतजनकत्वस्य तद्विषयफले आरोपेण फलस्य कर्मत्वनिर्वाहः। अत्र साध्यस्वभाव क्रियाजनकस्यैव कारकत्वेन फलस्य तन्निर्वाहाय व्यापारस्य साध्यत्वेन च भानं। तथा स्तोकाद्यर्थस्य धात्वर्थे फले साध्यत्वेन उपस्थिते सामानाधिकरणेन अन्वयात् द्वितीया सिद्ध्यति। अतः फलस्यापि साध्यत्वेन भानं। तस्मात् कृदन्तेपि धातोः असत्त्वभूतफलव्यापारवाच्यत्वम् अङ्गीकार्यमेव। अतएव ओदनस्य पाकः इत्युक्ते पाको भवति वा नष्टो वा इत्याद्याकाङ्क्षायाः दर्शनात् धातुपस्थाप्य क्रियायां तदसम्भवात्। अतः स्तोकाद्यर्थस्य धात्वर्थफले अन्वये फलस्य कर्मत्वात् समानाधिकरणस्यापि तत्त्वात् द्वितीया सिद्ध्यति। धात्वर्थव्यापारान्वये स्तोकपाकः इति पुल्लिङ्गताच्च सिद्ध्यति। व्यापारस्य कर्मतया ततो द्वितीयायाः अप्राप्तेः। एतादृशविषयविभागाय व्यापारस्य द्वेधा भानौ नाम साध्यत्वेन भानौ सिद्धत्वेन च भानौ इति शास्त्रेण उपदिष्टं। तत्र धात्वर्थव्यापारविशेषतया च भासमानव्यापारवादा एव लिङ्गस्य प्रवृत्तिः। घञयपापुंसि इति शास्त्रवचनमनुसृत्य घयन्तस्य पुंस्ततया तल्लिङ्गस्यैव स्तोकादेरपि अन्यथा व्यापारान्वये स्तोकं पचति इति तिङन्तस्थले इव अत्रापि स्तोकादेर्नपुंसकत्वापत्तिः। अतएव स्तोकापत्तिः इत्यादौ विशेष्यानुरोधेन स्तोकादेः स्त्रीत्वमपि सिद्ध्यति। तस्मात्
स्तोकपदार्थस्य धात्वर्थव्यापारान्वये स्तोकं पचति इति, धात्वर्थफलान्वये तु फलस्य कर्मत्वात् तत्समानाधिकरणस्यापि तत्त्वात् द्वितीयायां स्तोकं पाकः इति स्तोकपदार्थस्य धात्वर्थव्यापारान्वये तु स्तोकः पाकः इति च सिद्ध्यति। अतः धात्वर्थफलव्यापारयोः साध्यत्वेन भानौ घयन्ते सिद्धत्वेन च भानौ शास्त्रसिद्धौ। अयमत्र विशेषः। स्तोकादेः धात्वर्थव्यापारान्वयेपि प्रधानभूतगह्यर्थमुख्य अपेक्षितत्वस्य आवश्यकतया तत्कल्पनापेक्षया समुदायशक्त्युपस्थाप्य व्यापारान्वयमादाय तदुपपत्तिस्वीकारे लाघवम् अस्ति इति कातन्त्रपरिशिष्टकाराणाम् आशयः। यद्यपि वैयाकरणमतेपि विशिष्टशक्तिस्वीकारात् तदानुपूर्व्याः शक्ततावच्छेदकत्वकल्पनस्य आवश्यकतया गौरवम् उभयत्र समानमेव। कातन्त्रपरिशिष्टकाराणां मते गौरवं वर्तते, विशिष्टशक्तिस्वीकारवादिनां वैयाकरणानां च मतेपि गौरवो वर्तते, उभयत्र समानमेव। तथापि अवयवशक्तिग्राहकस्य भावे इत्यनुशासन बलात् सिद्धावस्थापन्नशक्तिः बोध्यते। अत्र च ऋषिवचनं वर्तते वैयाकरणमते। भावे इति सूत्रकरणम्। ओदनस्य पाकः इत्यादि कृदन्तेषु भिन्नपदवाच्य साधनादिकृतभेदेन भावस्य भेदावगमात् द्विवचन बहुवचनानि भवन्ति। यथा पाकौ पाकाः इत्येवं रीत्या। तिङन्ते तु न तथा, तत्र तु एकवचनमेव आस्यते भवद्भिः इत्येवम्। अत्र बीजभूतं कृत्तिङोः भावस्य वैषम्यप्रतिपादयश अस्ति खलु विशेषः तिङभिहितस्य भावस्य कृदभिहितस्य च। कृदभिहितो भावः द्रव्यवद्भवति इति सार्वधातुके यकुसूत्रस्य भाष्यकारस्य वचनमेव। तत्रैव प्रतिपाद्यते एतत् सर्वं। द्रव्यत्वेन प्रसिद्धः यः यो घटादिः तद्वत् कृद्वाच्योऽयं भावः। अत्र च भावे इति सूत्रमेव प्रमाणं। भावः भावना नाम क्रिया, सा च धातुत्वेन सकलधातुवाच्य। सर्वधातुवाच्यं क्रिया सामान्यं तद्विशेषः पाकादिश्च धातुविशेष्यवाच्यः। तत्र क्रिया सामान्यं भावशब्दार्थः, तिङ्वाच्यं लिङ्गसंख्यान्वययोग्यं साध्यावस्थापन्नं, कृदभिहितभावस्य लिङ्गसंख्यान्वययोग्यः सिद्धावस्थापन्नः इति कृत्तिङ्गभिहितयोः भावयोः वैषम्यो दृश्यते। एवं रीत्या घैशिक्त्यभिप्रायेणैव कृदभिहितो भावः द्रव्योद्भवति इति भाष्यकारैरुक्तम्। अतः धातुभागेन असत्तावस्थापन्न भावना अभिधाने न काचित् अनुपपत्तिः। एतावता अस्मिन् पाठे मुख्यांशानां सारः। कृदन्तेष्वपि भावनायाः प्रतीतिः न केवलं तिङन्तेषु। ओदनस्य पाके इत्यादौ धात्वर्थनिरूपितं कारकत्वं तद्विशेषः कर्मत्वादिकं च। स्तोकं पचति स्तोकं पाकः स्तोकः पाकः इत्यादि प्रयोगेषु विशेषः। तथा कृदभिहितो भावः द्रव्यवत् प्रकाशते इत्येते विषयाः अत्र यथाशास्त्रौ विचारिताः।